हरि ओं श्रीगुरुभ्यो नमः। श्री सीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रस्वामिने नमो नमः। श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डम् एकत्रिंशः सर्गः। श्रीरामकथाकथनम्। एवं बहुविधां चिन्तां चिन्तयित्वा महाकविः संशवे मधुरं वाक्यं वैदेह्या व्याजहारः। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः रुजुरासीन् महाशयाः। राजर्षीणां गुणश्रेष्ठः तपसा दर्शिभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले अंसारथिरुक्षुद्रो वृणे सत्यपराक्रमः मुख्यश्रेष्ठ्वागुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः पार्थिवव्यञ्जनैर्युक्तः पृथुश्री पार्थिवर्षभः पृथिव्यां चतुरन्दायां विश्रुता सुखदः सुखी तस्य पुत्रा प्रियो ज्येष्ठः ताराधिपनिपाननः रामो नाम विशेषज्ञः श्रेष्ठा सर्वधनुष्मदां रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता रक्षिता जीवलोकस्य धर्मस्य च परन्तपः तस्य सत्याभिसन्धस्य वृद्धस्य वचनात् पितुः स भार्यः सह च भ्राता वीरा प्रव्राजितो वनम् तेन तत्र महारण्ये मृगयां परिधावता राक्षसा निहता शूरा बहवः कामरूपिणः जनस्थानवधं श्रुत्वा हतोऽजघरदूषणो ततस्त्वमर्षावहृता जानकी रावणेन दो वञ्चयित्वा वने रामं मृगरूपेण मायया स मार्गमाणस्तां देवीं रामा सीतामनिन्दिताम् आशसादवने मित्रं सुग्रीवं नाम वानरं सुग्रीवेण प्रतिज्ञातं सीताया परिमार्गणं सुग्रीवस्याभिरामेण हरिराज्यं निवेदिताम् ततः स वालिनं हत्वा रामा परपुरञ्जयः प्रायच्छत्कविराज्यं तत् सुग्रीवाय महाबलः सुग्रीवेणाभिसन्दिष्टा हरया कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः अहं सम्पादिवचनात् शतयोजनमायदम् तस्या हेतोर्विशालक्ष्याः सागरं वेगवान् प्लुतः यथा रूपं यथा वर्णां यथा लक्ष्मीं विनिश्चिताम् अश्रौषं राघवस्याहं सेयमासादिता मया वीररामै विमुक्तासो वाचं वानरपुङ्गवः जानकी चापि तच्छ्रुत्वा विस्मयं परमं गदा ततः स वक्रशिखरे शान्ता सुकेशी केशसंवृतम् उन्नम्य वदनं भीरुः शिंशुपावृक्षमैच्छता निशम्य सीतावचनं कपेश्च दिशश्च सर्वा प्रदिशश्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ती सातिथ्यगुरुधं च तथाप्यधस्तान् निरीक्षमाणा तमचिन्त्यर्बुद्धिं तदर्श पिङ्गाधिपतेरमाद्यं मातात्मजं सूर्यमिवोदयस्तम्। इति श्रीमद्रामायणे सुन्दरकाण्डे एकत्रिंशः सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।